रस्यायै नमः रस्यायै नमः रणत्किङ्किणि मेखलायै नमः मेखलायै नमः रणत्किङ्किणि मेखलायै नमः रणत्किङ्किणि मेखलायै नमः रमायै नमः रमायै नमः राकेन्दु वदनायै नमः वदनायै नमः राकेन्दुवदनायै नमः राकेन्दुवदनायै नमः रति रूपायै नमः रूपायै नमः रतिरूपायै नमः रतिरूपायै नमः रति प्रियायै नमः प्रियायै नमः रतिप्रियायै नमः रतिप्रियायै नमः रक्षाकर्यै नमः कर्यै नमः रक्षाकर्यै नमः रक्षाकर्यै नमः राक्षसज्ञै नमः ज्ञै नमः राक्षसज्ञै नमः राक्षसज्ञै नमः रामायै नमः रामायै नमः रमण लम्पटायै नमः लम्पटायै नमः रमणलम्पटायै नमः रमणलम्पटायै नमः